श्रीगुरुभ्यो नमः। हरिः ओम गणानां त्वा गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिभिश्रीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु। गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः। हरिः ओम्। भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांतिः। नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षात् आत्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयोऽभिज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रथयति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरोम्। गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परधरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गणेशविद्या गणगर्षिः निःसृद्गायत्री छन्दः गणपतिर्देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं स सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः
ఆత్మలింగాయ నమః పరమాయ నమః పరమలింగాయ నమః ఏతత్ సోమస్య సూర్యస్య సర్వలింగకు స్థాపయతి పాణిమంత్రం పవిత్రం సద్యో జాతం ప్రపద్యామి సద్యో జాతాయ వై నమో నమః భవే భవేనాది భవే భవస్వమాం భవోద్భవాయ నమః వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కలలాయ నమః కలవికరణాయ నమో బలవికరణాయ నమో బలాయ నమో బలప్రమతనాయ నమః సర్వభూతగమనాయ నమో మనోన్మనాయ నమః అఘోరేభ్యో ఘోరేభ్యో ఘోరఘోరతరేభ్యః సర్వేభ్యः సర్వసర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యः తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్ ఈశానः సర్వవిద్యానాం ఈశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మ శివో మే అస్తు సదాశివో పురుషస్య విద్మసహస్రాక్షస్య మహాదేవస్య ధీమహి తన్నో రుద్రః ప్రచోదయాత్ తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్ తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతే ప్రచోదయాత్ తత్పురుషాయ విద్మహే మహాసేనాయ ధీమహి తన్నో నంది ప్రచోదయాత్ తత్పురుషాయ విద్మహే మహాసేనాయ ధీమహి తన్నో షణ్ముఖ ప్రచోదయాత్ వేదాత్మనాయ విద్మహే హిరణ్యగర్భాయ ధీమహి తన్నో బ్రహ్మ ప్రచోదయాత్ నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ వజ్రనఖాయ విద్మహే తీక్ష్ణదగ్ధ్రాయ ధీమహి తన్నో నారసింహ ప్రచోదయాత్ భాస్కరాయ విద్మహే మహద్యుతికరాయ ధీమహి తన్నో ఆదిత్య ప్రచోదయాత్ వైశ్వానరాయ విద్మహే లాలీలాయ ధీమహి తన్నో అగ్ని ప్రచోదయాత్ మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహి తన్నో దుర్గ ప్రచోదయాత్ సాయీశ్వరాయ విద్మహే సత్యదేవాయ ధీమహి తన్నః సర్వ ప్రచోదయాత్ సాయిరామాయ విద్మహే ఆత్మారామాయ ధీమహి తన్నో బాబా ప్రచోదయాత్ ఆంజనేయాయ విద్మహే రామదూతాయ ధీమహి తన్నో హనుమత్ ప్రచోదయాత్ సహస్రశీర్షం దేవం విశ్వాక్షం విశ్వశంభువం విశ్వం నారాయణం దేవమక్షరం పరమం పదం విశ్వతః పరమాన్ నిత్యం విశ్వం నారాయణం హరిం విశ్వమేవేదం పురుషత్వద్విశ్వమజీవదే అదం విశ్వస్యాత్మేశ్వరగం శాశ్వతగం వ్యోమచ్యుతం నారాయణం మహాజ్ఞేయం విశ్వాత్మానం పరాయణం నారాయణ పరో జ్యోతిరాత్మా నారాయణ పరః నారాయణ పరం బ్రహ్మతత్వం నారాయణ పరః నారాయణ పరో ధ్యాతా ధ్యానం నారాయణ పరః యశ్చ కించిత్ జగత్సర్వం దృశ్యతే శ్రూయతే వా అంతర్బహిస్తత్సర్వం వ్యాప్య నారాయణ స్థితః అనంతమవ్యయం కవిం సముద్రేందం విశ్వశంభువం పద్మలోచప్రదేహాయకం హృదయం చాప్యలోముఖం అగోనిష్టావిదస్థాంతేనాభ్యాముపరితిష్ఠతే ఆరమాలాకులం భాజ విశ్వస్యాయ బ్రహ్మహతే కన్వరం శిలావిస్వరం పత్యాగోషసన్నిభం అస్యాంతసుదరం దోక్షం తస్మిన్ ధర్మం ప్రతిష్ఠితం తస్య మధ్యే మహానగ్నిర్విశ్వార్జర్విశ్వతోముఖः సోగ్రభగవదం దక్షిణాహార విజలకవే సంధామయస్వం దేహమాపాదనమస్తకः తస్య మధ్యే వన్నిశిఖాన్యోర్ధ్వా వివస్థితः నీలతాగమధ్యస్థా విద్యుల్లేఖే వాశ్వరः నీవారశుకవత్తన్నీ పీతాభాస్వత్యనుపమా తస్యాః శిఖాయా మధ్యే పరమాత్మా వివస్థితः స బ్రహ్మ స శివ స హరిసేంద్ర శోకర పరమేశ్వరాన్ పృథగం సత్యం పరం బ్రహ్మ పురుషం విష్ణుంగళం ఊర్ధ్వరేదం విరూపాక్షం విశ్వరూపాయ వై నమో నమః నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ ఓం జాతవేదసే సునవామసో మమరాతి యతోనితః దివేదః సరప్రజదుర్గాని విశ్వానావేవ సింధుం దరిదాత్యగ్నే
आमग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरस्वते नमः अग्ने त्वं वारयानभ्यो अस्मान् स्वस्ति दुर्गान् विश्वा ओष्टवर्ते भोलानुर्वी भवातोकायतयायसीयो विश्वाणि नो दुर्गः जातवेदस्सिन्धुन्ननामादृजादिवर्षि अग्ने त्रिवन्मनसा घृणानोः अस्माकं बौद्ध्यवदाघृणाम् प्रतनाजितकं सहमानभग्रमग्निकुम्भुवे परमार्थस्थात् सरपल् दुर्गादिविश्वासामद्देवो दुरिदात्भिग्निः प्रत्नादिमेभ्योत्क्लेशनाथः दानव्यजदस्ति पाञ्चाग्नेर्धर्मं विप्रयस्वासमभ्यं दशोपगमायजस्व गोभिर्जुष्टमहिजोर्जिग्धं तवेन्द्रविष्णोरणसञ्चरेम आकस्य विष्णुमपि सम्पदानो वैष्णवीं लोकहिमादयन्ताम् आत्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ मेधा देवी दुषमाणा नागात् विश्वाजी भद्रासमनस्यमाना त्वया दुष्टा ददमाना दुरुक्तान् बृहत्पदेव विददे सुवीराः त्वया दुष्टरसुर्भवति देवे त्वया ब्रह्मा गदश्रीरसत्वया त्वया दुष्टश्चित्रं विन्दते वसुदानो भद्रविणो न मेधे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना भुवावादत्तां पुष्करस्रजाम् अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः देवीं मेधाधरस्वते सामां मेधासुरभिर्जुषभागस्वाहा आमाहां मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगतीजगम्याम् ऊर्ध्वस्वते पयसा बिन्वमाना सामां मेधासुप्रतीकाजुषन्ताम् मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो व्राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् कर्मणा न प्रजया धनेरत्यागेनैके मृतत्वमानजुः परेण नागं निहितं गुहायां विप्राजधेनत्यदयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थासन्न्यासयोगात् ते ब्रह्मलोके सुमरान्तकाले परामृतात् परिमुच्यन्ति सर्वे अखरं विभावं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यदघ्रस्थं तत्रापि दघ्रं गगनं विशोघस्तस्मिन् यथन्तस्तदुपासितभ्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यबोधो दैवभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यादृशु शिवतमा शिवं बभूव देदनो शिवाजनव्यायातमदयानो रुद्रमृणय याते रुद्रशिवा तनूरघोरापामकाशिनी यानस्तनुभाषन्तमया गिरिशन्धाभिचाकशीः आमिषं गिरिशन्तहस्ते विभर्षस्तभ शिवाङ्गिरध्रनाङ्गुरमाहिकं धे पुरुषं जगत् शिवेण वचसात्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगत् यक्ष्मकं सुमना असत् अद्य वोचदति भक्ता प्रथमो देव्योऽभिषगे अयीगुस्तु सर्वान् जम्भयन् सर्वाच्च यातु धान्यः असौ व्यस्ताम्रोरुणतु भभ्रस्तु मङ्गलः ये क्षेमाकं रुद्राभितो दिक्षुश्रुता सहस्रसो वैशाखं मेढयीमहे असौ व्योमसर्पतिनीलग्रीभो विलोहितः उदयं गोपादृशन्यदृशन्नतहार्यः उदयं विश्वाभूतानि दुष्टो मृडयादिनः नमो सुनीलग्रीवाय सहस्राक्षाय मीडुषेः अधो ये अस्यत्वानोऽहं देभ्यो करन्नमः प्रमुञ्चतन्वनस्तमुपयोराग्निहोर्जाम् आसुदेहस्त्रैषभपराधामगभो भव अभदत्य धनुस्त्वहं सहस्राक्षुते यशेर्यशल्याणामुखा शिवो न समना भव विद्यन्तनर्कवर्धिनो विशल्यो बाणभागम् उत अनेशन्नशेषवहापुरश्यनि सङ्गतिः यादेतन्मेरष्टमहस्ते बभूव देदनो यास्मान् विश्वतस्त्वमयक्ष्मया वरिभुज नमस्ते अस्त्वायुधायान तथायु धृष्णवेः उवाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिधे धन्वनो हेतुरस्मान् प्रणक्तु विश्वतः अधो हेतुस्तभारे अस्मन्निते हितम्
शंभवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय अग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ओम हर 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 ओम नमस्तोमाय रुद्राय नमस्ताम्राय चारुणाय नमः गंगाय पशुपतये नमः उग्राय भीमाय नमो अग्रे वदाय दूरे वदाय नमो हन्त्रे सहनीयते नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे तमयो भवे नमः शङ्कराय नमः नमः शिवाय शिवतराय नमः तीर्थ्याय गोल्याय नमः भार्याय भार्याय नमः प्रतरणाय ज्योत्तरणाय नमः आधार्याय लाभ्याय नमः षष्ट्याय फेन्याय नमः सिखत्याय प्रभाष्याय ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् शंच मे मयश्च मे प्रियञ्च मे घामश्च मे कामश्च मे सौमनसश्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे धैमश्च मे दृश्च मे विश्वञ्च मे महत्तमसंविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे श्रेयञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादुश्च मे दीर्घायुध्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शैलञ्च मे सूषा च मे सुदिनञ्च मे सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदं सर्वम् तद्बोधं यश्च भव्यम् अदामृतत्वस्येषानः यदन्नेनाधिरोहति एतावाणस्य महिमा अथोऽध्यायागुश्च पूरुषः आदोऽस्य विश्वाभूतानि त्रिपादस्यामृतनन्दिने त्रिपादोर्ध्वोदयेत् पुरुषः आदोऽस्येहाद्भवात् पुनः ततो विश्वं वक्रामद दाशनानशनेऽभि तस्माद्विराडजायत विराधो अधिपूरुषः स जातो अत्यरिष्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषः देवा यज्ञमदन्वतः असन्तोऽस्यासेधाज्यम् येष्मयत्मः सप्तास्यासन्वरिदेहः त्रिसप्तः समिदकृताः देवायत्यज्ञन्दन्भाराः अभद्नन् पुरुषं पशुं तं यज्ञं वरेशे प्रोक्षन् पुरुषं जातमकृतः तेन देवाय दन्ता साध्यालसुयश्च ये अस्माद्यज्ञात् सर्वहुता सम्प्रतं प्रहराज्यम् अशोकष्टागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये अस्माद्यज्ञात् सर्वहुतः सामानि जग्जरे छन्दागुंसि जग्गुरे तस्माद् यदस्तस्मादजायत अस्मादस्वाजायन्त एकेशो भयादतः गावो जग्गुरे तस्माद् अस्माज्जाता अजामयः यत्पुरुषं जतुः यदिदाभ्यकल्पयन् पुरंजमस्य गो बाहुरुपादा उच्छेदे ब्राह्मणोऽस्य मुखमासे बाहुराजन्यकृतः पूर्वोदस्य यत्वैश्चः अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादेन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्यामासिदन्तरिक्षम् शेष्णोद्यो समवर्तत अभ्यां भवमृतस्तोत्रात् तथा लोकागुम्कल्पयन् एताहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः न
नामानि कृत्वा विवदने यदास्ते राधा पुरस्ताद्यमुदाजहार शक्रप्रविद्वान् प्रतिसहस्रसहस्रदा त्वमेवं विद्वान् नमृतह्यमवते नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयन्तु देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानस्य सन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भुतसम्भूतप्रदव्येरसाक्ष विश्वकर्मणः समवर्तनादि तस्य त्वष्टा विदध्रूपवेदे तत्पुरुषस्य विश्वमाजानमग्रे वेदागमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तदेवं विद्वान् नमृतः भवति नान्यपन्था विद्यते यनाय प्रियापतिष्ठति गर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरेद्येनां कथमिच्छन्ति भेदतः यो देवेभ्यः नमते यो देवानां पुरोहितः ऊर्ध्वो यो देवेभ्यो जातः नवोलिकाय ब्राह्मये वशं ब्राह्मं जनयन्तः देवा अग्रे ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा हन्वते रीश्वरे लक्ष्मीष्टपत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरत्वनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजम् तन्नो अस्तु ध्रुपदे सञ्चतुष्पदे ॐ शान्तिः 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं संयतां देवनारायणि नमोऽस्तुते विदर्भबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समस्तसाईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशम्मयः दासोऽयमिति मामत्वा समस्तसाईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम अस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वरः हरिः ॐ दत्तत्रे साईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ॐ गजानन दीनावन पाहि गजानन दीनावन पाहि गजानन दीनावन पाहि गजानन दीनावन विदुरवदनाथ गगन पालन वदनाथ गगन पालन विदुरवदनाथ गगन पालन विदुरवदनाथ गगन पालन
నాగలింగం
बाबा साई बाबा साई बाबा साई बाबा साई बाबा परमपुरी के महाराजा ने साई हृदय मंदिर के राजा परमपुरी के महाराजा
Shiva
शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमो नमः शिवाय नमो नमः शिवाय शिवाय नमः शिव शिवाय नमः शिव शिवाय नमो शिव हरे राम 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 हरे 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 कृष्ण हरे कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे माता पिता किशोर करो हरि गुरु प्रार्थना करो कीर्तन गाते रहो हरे राम हरे राम राम हरे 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 कृष्ण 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 हरे कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण कृष्ण हरे हरे कृष्ण हरे हरे कृष्ण कृष्ण हरे हरे राधे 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 गोविंदा राधे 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 गोविंदा राधे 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 गोविंदा राधे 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 गोविंदा वृंदावन चंदा वृंदावन चंदा राधे राधे गोविंदा गोविंदा साधना साधीना बंधो राधे गोविंदा साधना साधीना बंधो राधे गोविंदा
राधा दीनबंधो राधे गोविंद राधे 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 गोविंद ओम नमः शिवाय शिवाय नमो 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 शिव शिव हर हर हराय नमो हर हर शिव शिव शिवाय नमो हर हर महादेवा हर हर महादेवा हर हर महादेवा ओम नमः शिवाय शिवाय नमो ओम नमः शिवाय शिवाय नमो डम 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 रूपाजे धिमित गंग बाजे हर महादेवा हर हर महादेवा हर हर महादेवा हर हर महादेवा शिवाय शिवाय नमो हमारा हम सारी के ऐसा प्रेम हमारा
राम हमारा, साईं राम हमारा। जैसे साईं है नाम तुम्हारा, शिरडी साईं अवतारा। हिंदू मुस्लिम सिख ईसाई सबका पालनहारा। साईं राम हमारा, साईं राम हमारा। साईं राम हमारा, साईं राम हमारा। साईं हमारा, हम साईं से ऐसा प्रेम हमारा। साईं राम हमारा, साईं राम हमारा। साईं राम हमारा, साईं राम हमारा। जैसे साईं है नाम तुम्हारा, शिरडी साईं अवतारा। हिंदू मुस्लिम सिख ईसाई सबका पालनहारा। साईं राम हमारा, साईं राम हमारा। साईं राम हमारा, साईं राम हमारा। हमारा हम साईं के हिसाब ओ बाबा, साईं बाबा। ओ बाबा, साईं बाबा। ओ बाबा, साईं बाबा। ओ बाबा, साईं बाबा। तीनों के दुख हरते बाबा, तीनों के दुख हरते बाबा। ओ बाबा, साईं बाबा। ओ बाबा, साईं बाबा। राम ही बाबा, कृष्ण ही बाबा।
शेखर प्रभु गुण गाए राम भक्त महावीर हनुमान प्रभु गुण गाए राम भक्त महावीर हनुमान नाथ नाथ कर प्रभु गुण गाए राम भक्त महावीर हनुमान राम सीताराम तेरा राम राम सीताराम तेरा राम राम सीताराम तेरा राम राम सीताराम तेरा राम नाथ नाथ कर प्रभु गुण गाए राम भक्त महावीर हनुमान राम सीताराम तेरा राम राम सीताराम तेरा राम प्रभु गुण गाए राम भक्त महावीर समस्त लोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा की जय।